पूजा पाठ, धर्म कर्म, अध्यात्म, रामायण, गीता, भागवत स्तोत्रों के मूल पाठ को श्रवण करने के लिए जुड़े हमारे इस चैनल से। ओम नमो भगवते वासुदेवाय। अथ नवमोऽध्यायः। श्रीमद्भागवत महापुराण के चतुर्थ स्कंध के नवम अध्याय के मूल पाठ को श्रवण करें। मैत्रेय उवाच त एवमुत्सन्न भया उरोक्रमे कृतावनामा प्रयुश्रीविष्टपं सहस्रशीर्षापि ततो गरुत्मता मधोर्वनं भृत्यदिद्रक्षयागतः स वै धिया योगविपाकतीव्रया हतपद्मकोशे फुरितं तडितप्रभं तिरोहितं सहसैवोपलक्ष्य बहिः स्थितं तद्वत्सं ददर्श तद्दर्शनेनागतसाध्वसहचिता भवन्तताङ्गं विनमय्य दण्डवत् दृग्मां प्रपश्यन् प्रबिबन्निवार्भको अश्चुम्बिन्निवास्येन भुजैरिवाश्लिखन् सतं विवक्षन्तमतद्विदं हरि ज्ञात्वास्य सर्वास्य च हृद्यवस्थितः कृताञ्जलिं ब्रह्ममयेन कम्बुना पस्पर्शबालं कृपया कपोले स वै तदेव प्रतिपादितां गिरः दैवीं परिज्ञातपरात्मनिर्णयः तं भक्तिभावोऽभ्यगृणादवत्सरं परिश्रुतोरुश्रवसं ध्रुवक्षिभिः ध्रुव उवाच सोऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीववत्यखिलशक्तिधरः स्वधाम्ना अन्याश्च हस्तचरणश्रवत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम् एकत्वमेव भगवन्निदमात्मसत्या मायाख्ययोरुगुणया महदाद्यशेषम् स्रष्टव्यानुविश्यं पुरुषस्तदशगुणेषु नानेव दारुकुविभावसुभद्विभासि त्वदत्तया वयुनयेदमुचष्ट विश्वं सुप्तप्रबुद्ध इव नाथ भवन् प्रपन्नः तस्यापवर्यशरणं तव पादमूलम् विस्मर्यते कृतविदां कथमार्तबन्धो नूनं विमुष्टमतयस्तव माययाति ये त्वां भवाप्ययविमोक्षणमन्यहेतोः अर्चन्ति कल्पकतरुं कुणपोपभोग्य मिच्छन्ति यत्स्पर्शर्जं निरयेऽपि नृणाम् या निवृत्तिस्तनूनुभृतां तव पादपद्मो ध्यानाद्भवञ्जनकथा श्रवणेन वा स्यात् सा ब्राह्मणी स्वमहिमन्यपि नाथ मा भूत् किं त्वन्तकासि लुलितात् तततां विमानात् भक्तिं मुहुः प्रवहतां त्वयि मे प्रसङ्गो भूयादनन्तमहताममलाशयानां येनाञ्जसोल्वणमुरुव्यसनं भवद्भिं नेस्वे भवद्गुणकथामृतपानमत्तः येन स्मरन्त्यतितरां प्रियमीशमर्त्यं ये चान्वदः सतुसुहृद्गृहवित्तदारा ये त्वब्जनाभवदीयपदारविन्द सौगन्ध्यलुब्धहृदये सुकृतः प्रसङ्गाः तिर्यन्नगद्विजसरीसृपदेव दैत्य
मर्त्यादिभिः परिचितं सद्सद्विशेषं रूपं स्तविष्ठमजते महदाद्यनेकं नातः परं वेद्यि न यत्रेवादः कल्पान्त एतदखिलं जठरेण ग्रहन् सेते पुमान् स्रद्रगन्तसखस्तदङ्के यन्याभिसिन्धुरुह काञ्चनलोकपद्मो गर्भे दुमान् भगवते प्रणतोऽस्मि तस्मै त्वं नित्यमुक्तपरिशुद्ध विबुद्धे आत्मा कूटस्थयादिपुरुषो भगवास्त्रधीशः यद्बुद्ध्यवस्थितमखण्डितया सदृष्टया दृष्ट्वा स्थितावधिमखो व्यतिरिक्तया से यस्मिन् विरुद्धगतयो ह्यनिखं पतन्ति विद्यादयो विविधशक्तयानुपूर्व्यात् तद्ब्रह्म विश्वभव मेकमनन्तमाद्यो मानन्दमात्रमविकारमहं प्रपद्ये सत्याशिखो हि भगवस्तव पादपद्मो मासीस्तथानुभजतः पुरुषार्थमूर्ते अप्येवमर्मे भगवान् परिपाति दीनान् वास्नेव वत्सकमनुग्रहकातरोऽस्मान् मैत्रेय उवाच अथाविष्टुत एवं वै सत्संकल्पेन धीमता भृत्यानुरुक्तो भगवान् प्रतिनद्येदमब्रवीत् श्रीभगवानुवाच वेदाहं ते व्यवसितं हृदि राजन्य बालको तत्प्रयच्छामि भद्रं ते दुरापमपि सुब्रत नान्यैरधितिष्ठितं भद्र यद्भाजिष्णु ध्रुवक्षिते यत्र ग्रहर्तताराणां ज्योतिषां चक्रमाहितं मेढ्यां गोचक्रवत्सा अश्नु परस्ताल्कल्पवासिनां धर्मोऽग्निः कश्यपः शुक्रो मुनयो ये वनौकसः चरन्ति दक्षिणीकृत्य भ्रमन्तो यत्सतारकाः प्रस्थिते तु वनं पित्रा दत्त्वा गां धर्मसंश्रयः खट्त्रिंशद्वर्षसाहस्रं रक्षिताभ्याहतेन्द्रियः तद्भ्रातर्युत्तमे नष्टे मृगयायां तु तन्मनाः अन्वेषन्ति वनं माता दावग्निं स प्रेक्ष्यति इष्ट्यां मां यज्ञहृदयं यज्ञै पुष्कलदक्षिणैः भुक्त्वाश्चेहाखिकं सत्या अन्ते मां सस्मरिष्यति ततो गन्तांसिमस्थानं सर्वलोकनमस्कृतम् उपरिष्टादृशिर्भ्यस्तं यतो नावर्तते गतः मैत्रेय उवाच इत्यर्चितः स भगवान् अतिदिश्यात्मनः पदं बालस्य पश्यतो धामो समगाद् गरुडध्वजः सोऽपि संकल्पजं विष्णोः पादसेवोपवासितं प्राप्यं संकल्पनिर्वाणं नातिप्रीतोऽभ्यवात्पुरं विदुर उवाच सुदुर्लभं यत्परमं पदं हरे मायाविनस्तच्चरणार्चनार्जितं लब्ध्वाप्यसिद्धार्थमिवैकजन्मना कथं स्वमात्मानमन्यतार्थवित् मैत्रेय उवाच मातुः सपत्न्या वाग्बाणैव हृदि विध्वस्तु तान् स्मरन् नैच्छन्यमुक्तिपते मुक्तिं तस्मात्तापमुवेयवान् ध्रुव उवाच समाधिना नैकभवेन यत्पदं विदुः सनन्दादयोर्धरेतसः मासैरहं खड्भिर्मुस्य पादयोः छायानुपेत्यापगतः प्रथममतिः
अहो बत ममानात्मं मंदभाग्यस्य पश्यतो भवक्षिदः पादमूलं गत्वा याचे यदन्तवत् मतिर्विदुर्सिता देवैः पतद्भिर्सहिष्णुभिः यो नारदवचस्तथ्यं नाग्राही खमसत्तमः दैवीं मायामुपाश्रित्य प्रसुप्त इव भिन्नदृक् तप्पे द्वितीये सति भ्रातृभ्रातव्यहद्रुजा मय्येतत्प्रार्थितं व्यर्थं चिकित्सेव गतायुषि प्रसाद्य जगदात्मानं तपसा दुष्प्रसादनं भवक्षिदमाया चेहं भवं भाग्यविवर्चितः स्वाराज्यं मक्षतो मौढ मायान्मानोभे भिक्षितो बत ईश्वराक्षीणपूर्णेन फलीकारानिवाधनः मैत्रेय उवाच न वै मुकुन्दस्य पदारविन्दयो रजो खुशस्तात् भवान्द्रसा जनाः वाञ्छन्ति तद्वया स्मृतेऽर्थमात्मनो यद्रक्षया लब्धमनः समुद्भयः अकर्ण्यात्मजमायान्तं समरेत् यथागतं राजात श्रद्धे भद्रम भद्रस्य कुतो मम श्रद्धाय वाक्यं देवर्षे हर्षवेगेन धर्षितः वार्तार्हतुरतिप्रीतो हारं प्रादान् महाधनं सदस्वं रथमारुह्य कार्तेश्वर परिष्कृतं ब्राह्मणैः कुलवृद्धैस्य पर्यस्तो मात्यबन्धुभिः शङ्खदुन्दुभिनादेन ब्रह्मघोषेण वेणुभिः निश्चक्रामपुरातूर्णो मात्मजाभीक्षणोत्सुक सुनोति हि सुरुचिस्तास्य महिष्योर्ग्मभूषितैः आरुह्य शिविकां सार्धमुत्तमेनाभिजग्मतुः तां दृष्टो पवनाभ्यास आयान्तं तरसारथात् औरुह्य नृपस्तूष्णमासाद्य प्रेम विह्वलः परीरेभेऽङ्गजं दोर्भ्यां दीर्घोत्कण्ठमना श्वसन् विश्वक्सेनाङ्घ्रिसंसर्प हताशेषाघबन्धनम् अथा जिघ्रन्मुहूर्तमूर्ध्निं शीतैर्नयनवारिभिः स्नापयामास तनयं जातोऽद्या मनोरथः अभिवन्द्य पितुः पादात् वासिभिश्चाभिमन्त्रितः ननाम मातरोषीसृणा संस्कृतः सञ्जनाग्रणी सुरुचिस्तं समुत्थाप्य पादावनतमर्भकम् परिस्वज्याह जीवेति वाष्पगदगदया गिरा यस्य प्रसन्नो भगवान् गुणैर्मैत्रादिभिर्हरिः तस्मै नमन्ति भूतानि निम्नमाप इव स्वयम् उत्तमस्य ध्रुवश्चो भावान्नोऽयं प्रेम विह्वलौ अंगसंगादुत्पदं वास्रौघ्रं मुहुरुद्धतुः सुनुतिरस्य जननीं प्राणेभ्योऽपि प्रियं सुतम् उपगुह्य जहावाधिं तदङ्गस्पर्शनिवृता पयस्तानाभ्यां शुश्राव नेत्रजैः सलिलैः शिवैः तदा भिषिच्यमानाभ्यां वीरवीरश्रुवो मुहुः तां सा संसुर्जनारागी दृष्टया ते पुत्र आर्हिता प्रतिश्च लब्ध निश्चरं नष्टो रक्षिता मण्डलं भुवः अभ्यर्चिस्त्वया नूनं भगवान् प्रणतार्हिहा तदनुध्यायिनो धीरा मृत्युजिग्युः सुदुर्जय लाल्यमानं जनैरेवं ध्रुवं सम्भ्रातरं नृपः आरोप्य कर्णी हृष्टः स्तूयमानो विपत्पुरं तत्तत्रोपसंक्लप्तैर्लस्मन्करतोरणैः सवृन्दैः कदलीस्तम्भैः पूगपोतैश्च तद्विधैः दूतपल्लववासास्रं मुक्तादाम विलम्बिभिः
उपस्कृतं प्रतिद्वारमपां कुम्भैः सदीपकैः प्राकारैर्गोपुरागारैः शातकुम्भपरिच्छदैः सर्वदोलङ्कृतं धीमद्युमानाशिखरद्युभिः मृष्टचत्वरथ्याष्ट्रमार्गचन्दनचर्चितं लाजाक्षतैः पुष्पफलैः तण्डुलैर्बलिभिर्युतं ध्रुवाय पथिदृष्टाय तत्र तत्र पुरश्रियः सिद्धार्थाक्षत दध्वम्बुर्दुर्वा पुष्पफलानि च उपजन्मुः प्रयुज्यमाना वात्सल्यादाशिखः सती श्रणमस्तदल्लुग्रगीतानि प्रविशद्भवनं पितुः महामणिव्रातमये स तस्मिन् भवनोत्तमये ललितो नितरां पित्रा न्यवसद्दिवि देववत् पयः फेन निभासय्या दान्तारुक्मपरिच्छदा आसनानि महार्हाणि यत्र रौक्मा उपस्करा यत्र स्फटिककङ्कुण्डेखु महामारकतेषु च मणिप्रदीपाया भान्ति ललनारत्नसंयुता उद्यनानि च रम्याणि विचित्रैरमरद्रुमैः कूजद्विहङ्गमिथुनैर्गायन्मत्तमधुव्रतैः वाप्यो वैदूर्यसोपानां पद्मोत्पलकुमुद्वतिः हंसकारण्डवकुलैर्जुष्टाश्चक्राहसारसैः उत्तानपादो राजर्षिः प्रभावं तनयस्य तं श्रुत्वा दृष्टवाद्भुततमं प्रपेदे विस्मयं परं वीक्षोढवयसं तं च प्रकृतीनां च सम्पदम् अनुरक्तप्रजं राजा ध्रुवं चक्रे भुवः पतिम् आत्मानं च यस्माकल्य विशाम्पतिं वनं विरक्तः प्रतिष्ठद् दुसन्नात्मनो गतिं श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थे स्कन्धे ध्रुवराज्याभिषेकवर्णनं नाम नवमोऽध्यायः। बोलिए वृंदावन बिहारी लाल की जय।